श्रीशनिस्तोत्रम्। ॐ शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः माटण्डजो यमः सौरी पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। ॐ श्री आञ्जनेय द्वादशनामस्तोत्रम्। हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। ॐ शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः माटण्डजो यमः सौरी पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। ॐ शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः माटण्डजो यमः सौरी पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। ॐ श्री आञ्जनेय द्वादशनामस्तोत्रम्। हनुमानञ्जनासूनो वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। ॐ शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः माटण्डजो यमः सौरी पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। हनुमानञ्जनासूनो वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। ॐ शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः। मार्तण्डजो यमः शौरी पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। ॐ श्री आञ्जनेय द्वादशनामस्तोत्रम्। हनुमानञ्जनासूनो वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। ॐ शनैश्चरः स्वधाकारी छायाभुः सूर्यनन्दनः। मार्तण्डजो यमः शौरी पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। हनुमानञ्जनासूनो वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। ॐ।